राजीवलोचनः श्रीमान् श्रीमानो रघुपुङ्गवः। रामभद्रः सदाचारो राजेन्द्रो जानकीपतिः। अग्रगण्यो वरेण्यश्च वरदः परमेश्वरः। जनार्दनो जितामित्रः परार्थेकप्रयोजनः। विश्वामित्रप्रियो दान्तः शत्रुजिच्छत्रुपापनः। सर्वज्ञः सर्वदेवादिः सारण्यो बलिमर्दनः। ज्ञानभाव्यो परिच्छेद्यो वाग्मी सत्यव्रतः शुचि। ज्ञानगम्यो दृढप्रज्ञः खर्ध्वंसी प्रतापवान्। द्युतिमान्मात्मवान् वीरो जितक्रोधो रिमर्दनः। विश्वरूपो विशालाक्षः प्रभुपरिवृढो दृढः। इसं खड्गधरं श्रीमान् कौसल्येयो नसूयकः। विपुलांसो महोद्रस्क परमेष्टिपरायणः। सत्यव्रतः सत्यधंसो गुरुः परमधार्मिकः। लोकज्ञो लोकवन्द्यश्च लोकात्मा लोककृत्परः। अनादिर्भगवान् सेव्यो जितमायो रघुद्वः। रामो दयाकरो दक्ष सर्वज्ञः सर्वपावनः। ब्रह्मण्यो नीतिमान् गोप्ता सर्वदेवमयो हरिः। सुन्दरः पीतवासाश्च शत्रुकारः पुरातनः। सम्यो महर्षिः कोदण्डी सर्वज्ञः सर्वकोविदः। कविः सुग्रीववरदः सर्वपुण्याधिकप्रदः। भाव्यो जितारिषड्वर्गो महोदारो घनासनः। सुकीर्ति आदिपुरुषः कान्तः पुण्यकृतागमः। अकल्मश्च चतुर्बाहुः सर्वावासो दुरासदः। मितभाषी निवृत्तात्मा स्मृतिवान् वीर्यवान् प्रभु। धीरो दान्तो घनश्यामः सर्वायुधविशारदः। अध्यात्मयोगनिलयः सुमनाः लक्ष्मणाग्रजः। सर्वतीर्थमयः शूरः सर्वज्ञफलप्रदः। यज्ञस्वरूपी यज्ञेशो जरामरणवर्जितः। वर्णाश्रमकरो वर्णी शत्रुजित् पुरुषोत्तमः। विभीषणप्रतिष्ठात्मा परमात्मा परात्परः। प्रमाणभूतो दुर्ज्ञः पूर्णः परपुञ्जयः। अनन्तदृष्टिरानन्दो धनुर्वेदो धनुर्धरः। गुणाकरो गुणश्रेष्ठः सच्चिदानन्दविग्रहः। अभिवन्द्यो महाकायो विश्वकर्मा विशारदः। विनीतात्मा वीतरागः तपस्वी स्वजनेश्वरः। कल्याणप्रकृतिः कल्पः सर्वेशः सर्वकामदः। अक्षयः पुरुषः साक्षी केशवः पुरुषोत्तमः। लोकाध्यक्षो महामायो विभीषणवरप्रदः। आनन्दविग्रहो ज्योतिर्हनुमत्प्रभुरव्ययः। भ्राजिष्णुसहनो भोक्ता सत्यवादी बहुश्रुतः। सुखदः कारणं कर्ता भवबन्धनविमोचनः। देवचूडामणिर्नेता ब्रह्मण्यो ब्रह्मवर्धनः। संसारोत्तरो रामः सर्वदुःखविमोत्कृतः। विद्वत्तमो विश्वकर्ता विश्वहर्ता च विस्कृतः। नित्यो नियतकल्याणः सीताशोकविनाशकृतः। काकुत्सः पुण्डरीकाक्षो विश्वामित्रभयापः। मारीच मथनो रामो विराधवदपण्डितः। दुःस्वप्ननाशनो रम्यः किरीटी त्रिदशाधिपः। महाधनुर्महाकायो भीमो भीमपराक्रमः। तत्त्वस्वरूपी तत्त्वज्ञः तत्त्ववादी सुविक्रमः। भूतात्मा भूतकृत्स्वामी कालज्ञानी महापटुः। अनिर्विणो गुणग्राही निष्कलङ्कः कलङ्कः। स्वभावबृहदः सग्नुः केशवस्थाणुरीश्वरः। भूताधिशम्भुरादित्यः स्थविष्ठः शाश्वतो ध्रुवः। कवची कुण्डली चक्री खड्गी भक्तजनप्रियः। अमृत्युर्जन्मरहितः सर्वजित् सर्वगोचरः। अनुत्तमो प्रमेयात्मा सर्वादिर्गुणसागरः। समः समात्मा समगो जटामुकुटमण्डितः। अजेयः सर्वभूतात्मा विश्वक्सेनो महातपः। लोकाध्यक्षो महाबाहुर्मृतो वेदवित्तमः। सहिष्णु सद्गतिः शास्ता विश्वयोनिर्महाद्युति। अतीन्द्र ऊर्जितः प्रांशु रूपेन्द्रो वामनो बली। धनुर्वेदो विधाता च ब्रह्मा विष्णुश्च शङ्करः। हंसो मरीचिगर्विन्दो रत्नगर्भो महामतिः। व्यासो वाचस्पतिः सर्वदर्पितासुरमर्दनः। जानकी वल्लभः पूज्य प्रकटः प्रीतिवर्धनः। सम्भवोतीन्द्रियो वेद्यो निर्देशो जाम्बवत्प्रभु। मदनो मथनो व्यापी विश्वरूपो निरञ्जनः। नारायणो गृणिः साधुर्जटायु प्रीतिवर्धनः। नैकरूपो जगन्नाथः सुरकार्यहितः स्वभु। जितक्रोधो जिताराति प्लवगाधि पराजदः। वसुधः सुभजो नैक मायो भव्य प्रमोदनः। चण्डासु सिद्धिदः कल्पः शरणागतवत्सलः। अगदो रोगहर्ता च मन्त्रज्ञो मन्त्रभावनः। सौमित्रिवत्सलो धुर्यो व्यक्ताव्यक्तस्वरूपघृक वसिष्ठो ग्रामणिः श्रीमान् नूकुलः प्रियंवदः अतुलः सात्विको धीरः सरासन विशारदः ज्येष्ठः सर्वगुणोपेतः शक्तिमांस्ताटकान्तकः वैकुण्ठः प्राणिनां प्राणः कमठः कमलापतिः गोवर्धनधरो मत्स्य रूपः कारुण्यसागरः कुंभकर्ण प्रभेत्ता च गोपी गोपलसंवृतः मायावी स्वापनो व्यापी रेणुकेय बलापः पिनाकमथनो वन्द्य समर्थनो गरुडध्वजः लोकत्रयाश्रयो लोक भरितो भरताग्रजः श्रीधर सद्गतिर्लोक साक्षी नारायणो बुधः मनोवेगी मनोरूपी पूर्णः पुरुषपुङ्गवः यदुश्रेष्ठो यदुपतिर्भूतावास सुविक्रमः तेजोधरो धरारश्च चतुर्मूर्तिर्महानिधिः चाडुर्मर्दनो दिव्यः शान्तो भरतवन्दितः शब्दातिगो गभीरात्मा कोमलाङ्गः प्रजागरः लोकगर्भशेषसायि क्षीराद्भिनिलयो मलः आत्मयोनिरदीनात्मा सहस्राक्ष सहस्रपात् अमृतांशुर्महागर्भो निवृत्त विषयस्पृहः त्रिकालज्ञो मुनिः साक्षी विहाय स गतिः कृते पर्जन्य कुमुदो भूतावासः कमललोचनः श्रीवत्सवक्षा श्रीवासो वीरः लक्ष्मणाग्रजः लोकाभिरामो लोकारिर्मर्दनः सेवकप्रियः सनातनतमो मेघः श्यामलो राक्षसाङ्कृतः दिव्यायुधधरः श्रीमान् प्रमेयो जितेन्द्रियः भूदेव वन्द्यो जनक प्रियकृत्प्रपितामहः उत्तमः सात्विकः सत्य सत्यसन्धस्त्रिविक्रमः सुव्रतः सुलभः सूक्ष्म सुघोष सुखदः सुधि दामोदरोच्युतः सारङ्गी वामनो मधुराधिपः देवकी नन्दनः सौरिः सुरः कैटभमर्दनः सप्ततालप्रभेत्ता च मित्रवंशप्रवर्धनः कालस्वरूपी कालात्मा कालः कल्याणदः कवि संवत्सर ऋतुः पोक्ष ह्ययनं दिवसो युगः तव्यो विभक्तो निर्लेपः सर्वव्यापी निराकुलः अनादिनिधः सर्व लोकपूज्यो निरामयः रसो रसज्ञः सारज्ञो लोकसारो रसात्मकः सर्वदुःखादिगो विद्या राशिः परमगोचरः शेषो विशेषो विगत कल्मषो रघुनायकः वर्णश्रेष्ठो वर्णबाह्यो वर्णो वर्णगुणोज्ज्वलः कर्म साक्ष्यमरं श्रेष्ठो देवदेव सुखप्रदः देवाधिदेवो देवर्षि देवासुरनमस्कृतः सर्वदेवमयश्चक्री सारङ्गपाणिरनुत्तमः मनोबुद्धिरहङ्कारः प्रकृतिः पुरुषोऽव्ययः अहल्या पावनः स्वामी पितृभक्तो वरप्रदः न्यायो न्यायी श्रीमान् नयो नगधरो ध्रुवः लक्ष्मीविश्वम्भरा भर्ता देवेन्द्रो बलिमर्दनः वाणारिर्मर्दनो यज्वा नुत्तमो मुनिसेवितः देवाग्रणिः शिव ध्यान तत्परः परमः परः सामगान प्रियो क्रूरः पुण्यकीर्तिः सुलोचनः पुण्यः पुण्याधिकः पूर्वः पूर्णः पूर्यिता रविः जटिलः कल्मषः ध्वान्त प्रभञ्जन विभावसुः अव्यक्तलक्षणो व्यक्तो दशासद्वीपकेसरी कलानिधिः कलारूपो कमलानन्दवर्धनः जयोजितारिः सर्वार्धिः समनोभवभञ्जनः अलङ्करिष्णुर्चलो रोचिष्णु विक्रमोत्तमः अंशु शब्दपतिः शब्द गोचरो रञ्जनो रघु निःशब्द प्रणवो माली स्थूल सूक्ष्म विलक्षणः आत्मयोनिरयोनिश्च सप्तजिह्व सहस्रपात् सनातनतमः सग्वी पेशलो जविनावरः शक्तिमान शङ्खभृन्नाथ गदा पद्मरथाङ्गभृत निरोहो निर्विकल्पश्च चिद्रूपो वितसाध्वसः शताननः सहस्राक्ष शतमूर्तिर्घनप्रभः हृत्पुण्डरीकशयनः कठिनो द्रव एव च उग्रो ग्रहपतिः कृष्णो समर्थोऽनर्थनाशनः अधर्मो शत्रुः रक्षोघ्नः पुरुहूतः पुरुष्टुतः ब्रह्मगर्भो बृहद्गर्भो धर्मधेनुर्नागमः हिरण्यगर्भो ज्योतिष्मान् सुललाटः सुविक्रमः शिवपूजारतः श्रीमान् भवानी प्रियकृद्वसी नरो नारायणः श्यामः कपर्दे नीललोहितः रुद्रः पशुपतिः स्वारुर्विश्वामित्रो द्विजेश्वर मातामहो मतरिस्वा विरिञ्चो विष्टरस्रवा अच्छोभ्य सर्वभूतानां चण्डः सत्यपराक्रमः वालखिल्यो महाकल्पकल्पवृक्ष कलाधरः निदाघस्तपनो मोघः श्लक्षणः प्रबला प्रहृत कबन्धनमथनो दिव्यः कुम्भग्रीवः शिवप्रियः शङ्खो नीलः सुनिष्पन्नः सुलभः शिशिरात्मकः असंसृष्टोऽतिथिशूरः प्रमाथि पापनास्कृतः। वसुस्रवः कव्यवाह प्रतत्तो विश्वभोजनः। रामो नीलोत्पलः श्यामो ज्ञानस्कन्धो महाद्युते। पवित्रपादः पापारिर्मणिपुरो नभो गतिः। उत्तराणो दुष्कृतिः दुर्धर्षो दुस्सहो भयः। अमृतेशोऽमृतवपुर्धर्मे धर्मकृपाकरः। भर्गो विवस्वानादित्यो योगाचार्यो दिवस्पतिः। उदारकीर्तिरुद्योगी वाङ्मयः सदसन्मयः। नक्षत्रमाली नाकेशः स्वाधिष्ठान षडाश्रयः। चतुर्वर्गफलो वर्गे शक्तित्रयफलं निधिः। निधानगर्भो निव्यार्जो गिरीशो व्यालमर्दनः। श्रीवल्लभः शिवारम्भः शान्तिर्भद्रः समञ्जसः। भूषयो भूत्कृतः भूतिर्भूषणो भूतवाहनः। अकायो भक्तकायस्थः कालज्ञानी महावटुः। परार्थवृत्तेरचलो विविक्तः श्रुतिसागरः। स्वभावभद्रो मध्यस्थः संसारभयनाशनः। वेद्यो वैद्यो विद्यगोप्ता सर्वामरमुनीश्वरः। सुरेन्द्रः करणं कर्म कर्मकृत्कर्मथोच्छजः। ध्येयो धुर्यो धराधीशः सङ्कल्पः सर्वरीपतिः। परमार्थः गुरुर्वृद्धः शुचिराश्रितवत्सलः। विष्णुर्जिष्णुर्विभुर्यज्ञो यज्ञेशो यज्ञपालकः। प्रभिविष्णुर्गशिष्णुश्च लोकात्मा लोकभावनः। केशव केशिः काव्यः कविः कारणकारणं। कालकर्ता कालशेषो वासुदः पुरुष्टुतः। आदिकर्ता वराहश्च माधवो मधुसूदनः। नारायणो नरो हंसो विश्वक्सेनो जनार्दनः। विश्वकर्ता महायज्ञो ज्योतिष्मान् पुरुषोत्तमः। वैकुण्ठः पुण्डरीकाक्षः कृष्णः सूर्यसुरार्चितः। नारसिंहो महाभीमो वक्रद्रष्टो नखायुधः। आदिदेवो जगत्कर्ता योगीशो गरुडध्वजः। गोविन्दो गोपतिर्गुप्ता भूपतिर्भुवनेश्वरः। पद्मनाभो हृषिकेशो धाता दामोदरः प्रभु। त्रिविक्रम त्रिलोकेशो ब्रह्मेश प्रतिवर्धनः। वामनो दुष्टदमनो गोविन्द गोपवल्लभः। भक्तप्रियोच्युतः सत्यः सत्यकीर्तिर्धृतिस्मृतिः। कारुण्यं करुणो व्यासः पापः शान्तिवर्धनः। सन्न्यासी शास्त्रतत्त्वज्ञो मन्दराद्रिनिकेतनः। बदरीनिलयः शान्तस्त तपस्वी वैद्युतप्रभः। भूतावासो गुहावासः श्रीनिवासः श्रियः पतिः। तपोवासो मुदावासः सत्यवासः सनातनः। पुरुषः पुष्करः पुण्यः पुष्कराक्षो महेश्वरः। पूर्णमूर्तिर्पुराणज्ञः पूर्णदः पूर्णवर्धनः। शङ्खे चक्रे गदे सारङ्गी लाङ्गले मुसले हले। किरीटी कुण्डली हारी मेखली कवची ध्वजे। योद्धा जेता महावीर्यः शत्रुजिच्छत्रुतापनः। शास्ता शास्त्रकरः शास्तं शङ्करः शङ्करस्तुतः। सारथि सात्विकिः स्वामी सामवेद प्रियः समः। पावनः साहसः शक्तिः सम्पूर्णाङ्गः समृद्धिमान्। स्वर्गदः कामदः श्रीदः कीर्तिदो कीर्तिनाशनः। मोक्षदः पुण्डरीकाक्षः क्षीराब्धिकृतकेतनः। सर्वात्मा सर्वलोकेशः प्रेरकः पापनाशनः। सर्वदेवो जगन्नाथः सर्वलोकमहेश्वरः। सर्गस्थित्यन्तकृतदेवः सर्वलोकसुखावहः। अक्षयः शाश्वतोऽनन्तः क्षयवृद्धिविवर्जितः। निर्लेपो निर्गुणः सूक्ष्मो निर्विकारो निरञ्जनः। सर्वोपाधिर्विनिर्मुक्तः सत्तामात्रव्यवस्थितः। अधिकारी विभुर्नित्यः परमात्मा सनातनः। अचलो निर्मलो व्यापी नित्यतृप्तो निराश्रयः। श्यामो युवा लोहिताक्षो दीप्तास्योमितभाषणः। आजानुबाहुः सुमुखः सिंहस्कन्धो महाभुजः। सत्यवान् गुणसम्पन्नः स्वयं तेजो सुदीप्तिमान्। कालात्मा भगवान् कालः कालचक्र प्रवर्तकः। नारायणः परं ज्योतिः परमात्मा सनातनः। विश्वसृड् विश्वगोप्ता च विश्वभोक्ता च शाश्वतः। विश्वेश्वरो विश्वमूर्ति विश्वात्मा विश्वभावनः। सर्वभूतसृहिंक्षान्तः सर्वभूतानुकम्पनः। सर्वेश्वरेश्वरः सर्वः श्रीमान् श्रितवत्सलः। सर्वगः सर्वभूतेशः सर्वभूताय स्थितः। अभ्यन्तरस्थस्तमः सक्षेता नारायणः परः। अनादिनिधः स्रष्टा प्रजापतिर्पतिर्हरिः। नरसिंहो हृषिकेशः सर्वात्मा सर्वदृग्वशी। जगतस्थस्थुश्चैव प्रभुर्नेता सनातनः। कर्ता धर्ता विधाता च सर्वेषां प्रभुरीश्वरः। सहस्रमूर्धा विश्वात्मा विष्णुविश्वदृगव्यः। पुराणपुरुषः स्रष्टा सहस्राक्षः सहस्रपात्। तत्त्वं नारायणो विष्णुर्वासुदेव सनातनः। परमात्मा परं ब्रह्म सच्चिदानन्द विग्रह। परं ज्योति परं धाम पराकाशः परात्परः। अच्युतः पुरुषः कृष्णः शाश्वतः शिव ईश्वरः नित्यः सर्वगतः स्थारुरुग्रः साक्षी प्रजापतिः हिरण्यगर्भः सविता लोककृल्लोकभृद्विभुः रामः श्रीमान् महाविष्णुर्जिष्णुर्देव हितावः तत्त्वात्मा तारकं ब्रह्म शाश्वतः सर्वसिद्धिदः अकारः वाच्यो भगवान् श्रीर्भुर्नीलापतिः पुमान् सर्वलोकेश्वरः श्रीमान् सर्वज्ञः सर्वतोमुखः स्वामी सुशीलः सुलभः सर्वज्ञः सर्वशक्तिमान् नित्यः सम्पूर्णकामश्च नैसर्गिक सुहृत्सुखी कृपापीयूषजलधि शरण्यः सर्वदेहिनां श्रीमान् नारायणः स्वामी जगतां पतिरीश्वरः श्रीशः शरण्यो भूतानां संसृताभीष्टदायकः अनन्तः श्रीपति रामो गुणभृन्निर्गुणो महान्। इति श्री आनंद रामायणे वाल्मीकिये श्रीराम सहस्रनाम स्तोत्रं सम्पूर्णम्।